सर्वतोमुखः सुलभः सुहृदसिद्धः शत्रुदच्छत्रुतापनः न्यग्रोधो दुम्भरो स्वस्थः चाणूरान्ध्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनगोजिन्यो भयकृद्भयनाशनः अनुद्रुवस्पृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कलितो योगी योगी सर्वकामदः आश्रमश्रवणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितागमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रिया घोरा प्रियकृत्प्रीतिवर्धनः विराय सकतिर्ज्योतिः सुरुचिर्भुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतबुद्भोक्ता सुखदो नैकदोऽग्रजः अनिर्विण्णः सदा वर्षी लोकाविष्कारमद्भुतः सनातनतमः कपिरव्ययः स्वस्ति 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 दक्षिणः अरौद्रकुण्डली चक्री विक्रमोद्युतशासनः शब्दादिशब्दसः शिशिरः सर्वरि